नमो नमः। अद्य वयं भाषायाः प्रकारविषये पठिष्यामः। भाषायाः प्रकाराः। व्यापकदृष्टिकोणेन पश्यामः चेत् भाषायाः प्रकाराः इमे वर्तन्ते। मानवभाषा, मानवेतरप्राणिभाषा, संकेतभाषा, शारीरिकभाषा, कूटभाषा, यंत्रभाषा, सूक्ष्मभाषा। एतत् व्यापकदृष्टिकोणं वर्तते। मानवभाषा, मानवेतरप्राणिभाषा, संकेतभाषा, शारीरिकभाषा, कूटभाषा, यंत्रभाषा, सूक्ष्मभाषा। एकैकशः पश्यामः। मानवभाषा का अस्ति? मानवमुखेन उच्चरिता भाषा मानवभाषा। अस्याः एव भाषायाः अध्ययनं भाषाविज्ञाने क्रियते। यथा संस्कृतं, हिन्दी, आङ्ग्लम् इत्यादयः भाषाः मानवभाषाः उच्यन्ते। संसारे जनानां याः भाषाः वर्तन्ते, जनैः कण्ठतालु आदि अभिघातेन उत्पन्नाः ये शब्दाः वर्तन्ते, तैः शब्दैः यद् वाक्यनिर्माणं भवति, तैः वाक्यैः यः विचारः प्रकटितः भवति, तद् विचारप्रकटीकरणं मानवभाषा इति। मानवेतरप्राणिभाषा। वस्तुतः न केवलं मानवः एव विचाराणाम् आदानप्रदानं करोति। प्रत्येकं जीवः स्वसम्प्रेषणं स्वस्मिन् समुदाये, स्वस्मिन् समाजे करोति एव। अतः अन्ये अपि प्राणिनः वदन्ति एव, कथञ्चित् सम्प्रेषणं कुर्वन्ति एव। अतः मानवेतरप्राणिभाषा। तत्र पशूनां भाषा। अश्वस्य प्रशिक्षकः अश्वस्य भाषां जानाति, अश्वं शिक्षयति। शुनकस्य प्रशिक्षकः शुनकस्य भाषां जानाति, कथं तस्य प्रशिक्षणं करणीयम्। अत एव बहुधा विस्फोटादिक अन्वेषणे पशवः साहाय्यं कुर्वन्ति। गजस्य भाषां गजपालकः जानाति। इत्थं पशूनां भाषा भवति। विडालः कदा दुग्धम् इच्छति, विडालपालकः तस्य भाषां जानाति एव। अतः पशवः अपि वदन्ति, कथञ्चित् सम्प्रेषणं कुर्वन्ति। वानरः दृष्टः खलु। वानरः यदा भीतः भवति तदानीं तस्य ध्वनिः भिन्नः भवति। यदा सः क्रोधी भवति तदा तस्य ध्वनिः भिन्नः भवति। पुनः विभिन्नप्रकारिकां भाषाम् उत्पादयितुं वानरः समर्थः भवति। अतः जन्तोः विकासस्तरं दृष्ट्वा भाषा भिन्ना भवति। पक्षिणां भाषा। कथं दूरात् देशात् पक्षिणः अन्यत् देशं प्रति आगच्छन्ति, कः तान् सूचयति। निश्चयेन परस्परं ते सूचयन्तः भवन्ति। अतः तेषां ध्वनयः भिन्नाः भवन्ति। पिकस्य ध्वनिः श्रावणमासे भिन्नः भवति। यदा पिकः क्रोधी भवति, यदा वयं प्रत्युत्तरं दद्मः तदानीं पिकः क्रोधितः सन् अन्यामेव भाषां जनयति, अन्यम् एव ध्वनिम् उत्पादयति। अतः पक्षिणां भाषा भवति। शुकः तु प्रसिद्धः वर्तते। शुकस्य भाषा, शुकः अनुकरणमपि कर्तुं शक्नोति मानवस्य। अतः शुकः कदा किं वदति, शुकस्य भाषां ज्ञात्वा पक्षिविज्ञानी एव सम्प्रेषणम् अधिगन्तुं शक्नोति। अतः पक्षिणां भाषा। पादपानां भाषा। पादपविज्ञानिनः पादपानां भाषाम् अधिगच्छन्ति। वस्तुतः तत्र ध्वनिः नापि भवति, अथवा कुत्रचित् कस्मिंश्चित् पादपविशेषे ध्वनिः भवेदपि, वयं न जानीमः। पादपविज्ञानिनः एव पादपानां भाषाम् अधिगच्छन्ति।
कीटादीनां भाषा। कीटादयः सूक्ष्मजीवाः ये भवन्ति तेषामपि सम्प्रेषणं भवति स्वसमुदाये, अतः तैः उच्चरिता भाषा कीटादीनां भाषा उच्यते। मशकस्य यदा सः कर्तितुम् आगच्छति तदानीं भिन्नं ध्वनिम् उत्पादयति। यदा मशकाः पङ्के उपविष्टाः भवन्ति तदानीं तेषां गानं भिन्नं भवति एव, अतः मानवेतरप्राणिभाषा अपि भवति। संकेतभाषा। संकेतभाषा इत्युक्ते अस्माकं शरीरेण संकेतैः यदुच्यते सा भाषा संकेतभाषा अस्ति। यथा हस्तेन आह्वानं कुर्मः, शिरसा स्वीकृतिः। यदि कश्चन प्रश्नं करोति चेत् वयं आम् उत न इति विकल्पद्वये सति वयं शिरसा स्वीकृतिं कुर्मः अथवा अस्वीकृतिं कुर्मः। संकेतभाषा। नेत्रसञ्चालनं नेत्रेणापि उच्यते, अतः नेत्रयोः अपि भाषा भवति संकेतभाषा। मूकानां चेष्टा संकेतभाषायाः सर्वोत्तमम् उदाहरणमस्ति। वयं वार्ताः पश्यामः, मूकानां वार्ताः, तत्र संकेतैः सर्वं निगदितं भवति, अतः संकेतभाषा अपि सम्प्रेषणे समर्था एका भाषा वर्तते। शारीरिकभाषा। शारीरिकभाषा वस्तुतः शरीरे अङ्गानि भवन्ति, अङ्गैः अपि यत् चेष्टितं भवति तत्तु संकेतभाषायाम् अन्तर्भवति। शारीरिकभाषायां किम् अन्तर्भवति? शारीरिकभाषायां तु शरीरेण उद्दीपके सति अर्थात् विशिष्टायां दशायां स्वयमेव अनायासेन या भाषा उच्यते शरीरेण सा शारीरिकभाषा वर्तते। संवेगजन्यभाषा एषा उच्यते। अस्माकं शरीरे संवेगाः भवन्ति, यथा क्रोधः, हास्यं, प्रेम, कारुण्यम् इत्यादि संवेगाः भवन्ति। क्रोधे बाहुस्फुरणं यथा, यदा क्रोधः भवति तदानीं बाहुः स्फुरति। बाहोः स्फुरणं दृष्ट्वा वयं वक्तुं शक्नुमः अयं जनः क्रोधी वर्तते। क्रोधे बाहुस्फुरणं जनः अवरोद्धुं न शक्नोति, बाहुस्फुरणं भविष्यति एव, अतः शरीरभाषायाः विज्ञानिनः अपि भवन्ति। ते शारीरिकभाषाम् अधिगत्य कः जनः अपराधी वर्तते, कः जनः अपराधी नास्ति इति निर्णयं कुर्वन्तः भवन्ति। भये नेत्रयोः विकासः। कश्चन जनः कुकृत्यं कृतवान्, कश्चित् उपरि आगतः, तदानीं तस्य नेत्रयोः विकासः भवति। तदानीं वयं ज्ञातुं शक्नुमः अत्र भयं वर्तते। भयस्य, भयभावनायाः, भयविचारस्य सम्प्रेषणम् अनया। यथा दुःखे शरीरस्य शैथिल्यं भवति, अश्रुवेगः भवति, इत्थम् अभिज्ञानशाकुन्तले उक्तं वर्तते। कण्ठः स्तम्भित बाष्पवृत्तिकलुषः चिन्ताजडं दर्शनम्। दुःखकारणात् कण्ठः अवरुद्धः भवति। कण्ठावरोधेन वयं ज्ञातुं शक्नुमः अस्य शरीरे दुःखं वर्तते, अतः दुःखस्य सम्प्रेषणं कण्ठावरोधपूर्वक शारीरिकभाषया प्रतिपादितः, सम्प्रेषितः वर्तते। कूटभाषा, कोड लैंग्वेज उच्यते। कूटभाषा मानवनिर्मितभाषा भवति, गोपनीया भाषा एषा भवति। ये सदस्याः परस्परं कूटानां शक्तिं जानन्ति तेषां कृते एव सा कूटभाषा सम्प्रेषणयोग्या भवति। यथा सैनिकानां परस्परं गुप्तसङ्केताः भवन्ति। यदि मध्ये कश्चन आतङ्कवादी भवति चेत् सः आतङ्कवादी सैनिकानां गुप्तसङ्केतानां सम्प्रेषणम् अवगन्तुं न शक्नोति। पुनः आतङ्कवादिनामपि परस्परं सन्देशाः भवन्ति। ते यद्वदन्ति तस्य सः अर्थः, सामान्य अर्थः, लोकप्रसिद्धः अर्थः नैव भवति। तैः तत्र
विशिष्टः अर्थः प्रदत्तः भवति। अतः आतङ्किनां परस्परं सन्देशाय भवन्ति, तत्र परस्परं ते एव सम्प्रेषणं कुर्वन्ति, अधिगमनं कुर्वन्ति। पदार्थानां स्वकल्पितानि नामानि, तत्र किं भवति कूटभाषायां, कस्मिन् पदार्थे का शक्तिः वर्तते इति स्वयं कूटभाषायाः निर्माता ददाति, येन अन्ये जनाः तस्याः भाषायाः अथवा तस्य शब्दस्य अर्थं न जानीयुः। यथा बहवः जनाः खोखा इति वदन्ति, खोखा इति वदनेन लक्षरूप्यकाणां ज्ञानं भवति अथवा कोटिरूप्यकाणां ज्ञानं भवति। कूटभाषा। यन्त्रभाषा, यन्त्राणामपि भाषा भवति। यन्त्राणि यया भाषया मानवेन सह सम्पर्कं कुर्वन्ति सा भाषा यन्त्रभाषा। सङ्गणकादिषु प्रयुक्ता भाषा यन्त्रभाषा वर्तते। यथा जावा भाषा, कोबोल् भाषा, HTML भाषा, अन्याः अपि भाषाः वर्तन्ते। पुनः न केवलं सङ्गणके प्रयुक्ता भाषा यन्त्रभाषा, अपि तु अन्यानि अपि यन्त्राणि भवन्ति। मशीन् लैंग्वेज एतस्याः नाम वक्तुं शक्नुमः। सूक्ष्मभाषा, वस्तुतः एतन्नाम्ना कुत्रापि भाषायाः वर्गीकरणं न मिलति, तथापि अस्माभिः चिन्तितं वर्तते एषापि भाषा वर्तते एव। कर्ट् लेविन् महोदयः आसीत् एकः मनोवैज्ञानिकः, तस्य आसीत् क्षेत्रसिद्धान्तः। क्षेत्रसिद्धान्ते सः वदति यत् प्रत्येकं जनस्य एकः परिधिः भवति। परिधेः यदा अतिक्रमणं भवति तदानीं तस्य भिन्नः व्यवहारः भवति। अतः सूक्ष्मभाषा, यदा नितान्ते निर्जने यः जनः निवसति, तस्य गृहं वर्तते, सः जनः यदि जनसम्मर्दे क्षेत्रे तिष्ठति चेत् तदानीं तस्य शरीरे विभिन्नानि परिवर्तनानि भवन्ति। सः सुखं नानुभवति, दुःखम् अनुभवति, विपरीतम् अनुभवति। वस्तुतः तस्य शरीरे साक्षात् किमपि कष्टं न भवति, परन्तु तथापि सः अनुकूलं नानुभवति इति क्षेत्रसिद्धान्तः। यथा वयं रेलयानेन गच्छामः, केचन तादृशाः भवन्ति, एकस्यां शायिकायां बहवः उपविशन्ति चेत् तदानीं क्लेशं नानुभवन्ति, परन्तु केचन तादृशाः भवन्ति येषां कृते बहु उद्घटितं क्षेत्रं प्रियं भवति, वाञ्छितं भवति। पुनः सूक्ष्मभाषा मनोवैज्ञानिकी भाषा भवति, परा मनोवैज्ञानिकी भाषा भवति सूक्ष्मभाषा। अत्र वयम् अस्माकं प्रेतादीनां भाषामपि वक्तुं शक्नुमः, सूक्ष्मभाषायां सा भाषा अपि अन्तर्भवति। भाषाशास्त्रदृष्टिकोणेन, वस्तुतः इतः पूर्वं याः भाषाः उक्ताः तासां भाषाणाम् अध्ययनं अस्माभिः न क्रियते, तत्र केवलं मानवभाषायाः अध्ययनमेव क्रियते। अतः भाषाशास्त्रदृष्टिकोणेन मानवभाषायाः कति प्रकाराः वर्तन्ते इति पश्यामः। मातृभाषा, मातृभाषा का भवति? मातुः भाषा मातृभाषा। एकः शिशुः सर्वप्रथमं मातुः भाषामेव अधिगच्छति। यस्य या मातृभाषा, सः जनः तस्यां भाषायां विचारप्रकटीकरणे, चिन्तने अत्यन्तं समर्थः भवति। अतः मातृभाषा सर्वप्रथमा भाषा वर्तते शिशोः जीवने। क्षेत्रीयभाषा, तस्मिन् क्षेत्रे उच्यमाना भाषा क्षेत्रीयभाषा उच्यते। यथा वयं बिहारं पश्यामः, बहवः चिन्तयन्ति क्षेत्रीयभाषा प्रादेशिकी भाषयोर्मध्ये कः भेदः। तत्र वयं वदामः, यथा अस्माकं भारते बिहारप्रान्तः वर्तते, तस्मिन् प्रान्ते भाषाद्वयं वर्तते, भोजपुरी भाषा, मैथिली च। तत्र भोजपुरक्षेत्रस्य भाषा, क्षेत्रीयभाषा भोजपुरी वर्तते, मैथिलक्षेत्रस्य क्षेत्रीयभाषा मैथिली वर्तते। प्रादेशिकभाषा, एकस्मिन् प्रदेशे उच्यमाना भाषा
प्रादेशिकभाषा भवति। राजभाषा राजभाषा राजकार्यस्य भाषा राजभाषा। यस्यां भाषायां आदेशाः सूचनाः आगच्छन्ति, पत्रादिकव्यवहारं कर्तुं शक्नुमः, सा भाषा राजभाषा। यथा भारतस्य राजभाषा हिन्दी वर्तते प्रथमा, द्वितीया आङ्ग्लं वर्तते। पुनः राजभाषा प्रदेशानामपि भवति। प्रत्येकं भारतीयप्रदेशस्य राजभाषा भिन्ना भवितुं शक्या वर्तते। केन्द्रस्य भाषा तु हिन्दी आङ्ग्लं वर्तेते, परन्तु प्रत्येकं राज्यं पश्यामः। यथा उत्तराखण्ड राज्यस्य प्रथमा राजभाषा हिन्दी वर्तते, द्वितीया राजभाषा संस्कृतमस्ति। हिमाचले अपि तथैव वर्तते। अतः राजभाषा राजकार्यस्य भाषा राजभाषा भवति। राष्ट्रभाषा कदाचित् जनाः हिन्दीमेव राष्ट्रभाषां वदन्ति, परन्तु तथा नास्ति। अथवा एकस्मिन् राष्ट्रे सर्वाधिकप्रयुक्ता भाषा राष्ट्रभाषा इति अपि न भवति। वस्तुतः एकस्य राष्ट्रस्य संविधानेन स्वसंविधाने अङ्गीकृताः भाषाः राष्ट्रभाषारूपेण भवन्ति। अतः अस्माकं भारते 22 भाषाः संवैधानिकभाषाः वर्तन्ते। 8म्याम् अनुसूच्यां याः भाषाः गणिताः वर्तन्ते ताः सर्वाः अपि राष्ट्रभाषाः वर्तन्ते। अतः सम्पर्कभाषा जनाः यया भाषया परस्परं सम्पर्कं कुर्वन्ति साधारणी एषा भाषा भवति। जनाः तां भाषां वक्तुं तया भाषया परस्परं विचारविनिमयं कर्तुं समर्थाः भवन्ति। एषा भाषा सम्पर्कभाषा उच्यते। विदेशीयभाषा स्पष्टमस्ति, शब्देनैव एकस्मिन् देशे अन्यदेशस्य भाषा विदेशीयभाषा भवति। यथा अस्माकं भारते जर्मनी विदेशीयभाषा वर्तते, रशियन् विदेशीयभाषा वर्तते। इत्थम्। अन्ताराष्ट्रीयभाषा वस्तुतः एतद् विश्वम् एकं कुटुम्बं वर्तते। एतस्य विश्वकुटुम्बस्य विचारविनिमयः कथं भवति? अतः काचित् भाषा स्वीकरणीया एव, यया भाषया सर्वेपि देशाः परस्परं विचारविनिमयं कुर्युः। अतः अन्ताराष्ट्रीयभाषायाः स्थानम् अधुना आङ्ग्लस्य पार्श्वे वर्तते। अन्ताराष्ट्रीयभाषा सम्पूर्णेऽपि विश्वे प्रयुज्यमाना भाषा अन्ताराष्ट्रीयभाषा वक्तुं शक्या वर्तते। सांस्कृतिकभाषा सांस्कृतिकी भाषा प्रत्येकं समाजस्य एका संस्कृतिः वर्तते। भारते यः समाजः वर्तते तत्र भारतीया संस्कृतिः। संस्कृत्याः तत्त्वानि यस्यां भाषायां वर्तन्ते सा भाषा सांस्कृतिकी भाषा। सांस्कृतिकी भाषा बहुकालतः आदितः तं समाजं सिञ्चन्ती भवति। अतः सा भाषा सांस्कृतिकी भाषा। भारतस्य सांस्कृतिकभाषायाः गौरवं संस्कृतस्य पार्श्वे वर्तते। संस्कृते भारतीयसंस्कृतेः तथ्यानि सर्वेपि विचाराः निगदिताः सन्ति। अतिथिदेवो भव, मातृदेवो भव, पितृदेवो भव, स्वाध्यायान् न प्रमदितव्यम्, अहर्निशं सेवामहे, सत्यमेव जयते इत्यादीनि सांस्कृतिकतथ्यानि संस्कृतभाषायामेव वर्तन्ते। अन्याः सर्वाः अपि भाषाः अल्पकालस्थायिन्यः भवन्ति, परन्तु सांस्कृतिकी भाषा चिरकालं यावत् जीवति। अतः वयं पश्यामः सम्पूर्णे संसारे भारतस्य संस्कृतिः प्राचीनतमा वर्तते, यतोहि भारतस्य सांस्कृतिकी भाषा अपि प्राचीनतमा वर्तते। मानकभाषा जनैः अङ्गीकृता भाषा मानकभाषा। पतञ्जलिरपि वदति, गावी गोणी गोता गोपोतलिकेत्यादयः बहवो ह्यपभ्रंशाः प्रत्येकं भाषायाम्
अपभ्रंशशब्दाः भवन्ति। जनाः, शिक्षिताः जनाः अथवा सभ्याः जनाः यस्याः भाषायाः येषां शब्दानां प्रयोगं कुर्वन्ति तेषां शब्दानां सूचीकरणं क्रियते, मानकीकरणं क्रियते। अस्मै अर्थाय अयं शब्दः प्रयोक्तव्यः इति स्वीकारोक्तिः एव मानकीकरणम्। अस्माकं हिन्दीभाषायाः उदाहरणम् एतद्विषये स्वीकरणीयमस्ति। एतेन सम्यक्तया स्पष्टता भविष्यति विषये। यदा भारतेन्दुहरिश्चन्द्रः आगतः तदानीं भारतस्य कापि भाषा तादृशी नासीत् या भाषया वयं राज्यस्य कार्याणि कर्तुं शक्नुमः, अथवा बहव्यः उपभाषाः आसन्। भाषारूपेण का अङ्गीकरणीया, यया अधिकांशतः जनाः परस्परं व्यवहारं कुर्वन्ति। अतः भारतेन्दुहरिश्चन्द्रेण समाचारपत्रे शब्दावलिः प्रकाशिता भवति स्म। तत्र ये शब्दाः प्रयोक्तव्याः अथवा इमे शब्दाः हिन्दीभाषायाः वर्तन्ते। एषा परम्परा अग्रे हजारीप्रसादद्विवेदिना पत्रिकाप्रकाशनेन अग्रे नीता वर्तते। अतः मानकभाषा। इत्थमाशा से वयं भाषायाः प्रकारान् सम्यक्तया ज्ञातवन्तः, व्यापकदृष्टिकोणमपि दृष्टवन्तः, भाषाशास्त्रदृष्टिकोणमपि